ॐ आसत्येन रजसा वर्तमानो निवेशयन्नमृतं मर्त्यं च हिरण्ययेन सविता रथेन देवो याति भुवनाभिपश्यन् अग्निं धूतं वृणीमहे होतारं विश्ववेदसम् अस्य यज्ञस्य सुक्रतुम् येषामीशे पशुपतिः पशूनां चतुष्पदामुत च द्विपदा निष्क्रीतोऽयं यज्ञियं भागमेतुरायस्पोषा यजमानस्य सन्तो ॐ अधिदेवता प्रत्यधिदेवता सहिताय आदित्याय नमः ॐ आप्यायस्व समेतु ते विश्वतः सोमवृष्णियम् भवावाजस्य सङ्गते अप्सु मे सोमो अब्रवीदन्तर्विश्वानि भेषजा अग्निं च विश्वशम्भुवमापश्च विश्वभेषजे गौरीमिमाय सलिलानि तक्षत्येकपदी द्विपदी सा चतुष्पदी अष्टापदी नवपदी बभूवुषी सहस्राक्षर परमे व्योमन् ॐ अधिदेवता प्रत्यधिदेवता सहिताय सोमाय नमः ॐ अग्निर्मूर्धादिवः ककुप्पतिः पृथिव्या अयम् अपागुं रेतागुंसि जिन्वते स्योना पृथिवी भवानृक्षरा निवेशने यच्छानः शर्म सप्रथाः क्षेत्रस्य पतिना वयगुं हितेनेव जयामसे गामश्वं पोषयित्नुवासनो मृडातीदृशे ॐ अधिदेवता प्रत्यधिदेवता सहिताय अङ्गारकाय नमः ॐ उद्बुद्ध्य स्वाग्ने प्रतिजागृह्येन मिष्टापूर्ते सगुं सृजेतामयं च पुनः कृण्वग्स्त्वा पितरं युवानमन्वातागुं सेत्वहितन्तुमेतम् इदं विष्णुर्विचक्रमे त्रेधा निधदे पदम् समूढमस्य पागुं सुरे विष्णोरराटमसि विष्णोः पृष्ठमसि विष्णोस्तप्ते स्थो विष्णोस्यूरसि विष्णोः ध्रुवमसि वैष्णवमसि विष्णवे त्वा ॐ अधिदेवता प्रत्यधिदेवता सहिताय बुधाय नमः ॐ बृहस्पते अतियधर्यो अर्हाद्युमद्विभाति क्रतुमज्जनेषु यद्दीदयच्च वसर्त प्रजात तदस्मासु द्रविणं देहि चित्रम् इन्द्रमरुत्व इह पाहि सोमं यथाशार्याते अपि बस्सुतस्य तव प्रणीति तव शूरशर्मन्ना विवासन्ति कवयस्सु यज्ञाः ब्रह्मजज्ञानं प्रथमं पुरस्ताद्विसीमतः सुरुचो वेद आवह स बुद्ध्या उपमा अस्य विष्टा सतश्च योनिमसतश्च विवह ॐ अधिदेवता प्रत्यधिदेवता सहिताय बृहस्पतये नमः ॐ प्रवः शुक्राय भानवे भरद्वगुं हव्यं मतिं चाग्नये सुपूतम् यो दैव्यानि मानुषा जनोगुष्यन्तर्विश्वानि विद्मना जिगाते इन्द्राणि मासु नारिषु सुपत्नी महमश्रवम् न ह्यस्या अपरं च न जरसामरते पतिः इन्द्रं वो विश्वतस्परिहवामहे जनेभ्यः अस्माकमस्तु केवलः
ॐ अधिदेवता प्रत्यधिदेवता सहिताय शुक्राय नमः। ॐ शन्नो देवीरभिष्टय आपो भवन्तु पीतये शंयोरभिश्रवन्तु नः। प्रजापतेन त्वदेतान्यन्यो विश्वा जातानि परिता बभूव। यत्कामास्ते जुहुमस्तन्नो अस्तु वयग्रस्यामपतयोरयेणाम्। इमं यमप्रस्तरमाहि सीदाङ्गिरोभिः पितृभिः संविधानः। आत्वा मन्त्रा कविशस्तावहन्त्वेना राजन् हविषामादयस्व। ॐ अधिदेवता प्रत्यधिदेवता सहिताय शनैश्चराय नमः। ॐ कयानश्चित्र आभुवदूते सदा वृधः सखा कया सचिष्टया वृथा। आयङ्गौ प्रश्निरक्रमे दशनन् मातरं पुनः पितरं च प्रयंसुवः। यत्ते देवे निरर्तिराभवन्धदामग्रीवा स्वविचत्यम्। इदं ते तद्विश्याम्यायुषो न मद्या ददाजीव पितुमद्य प्रमुक्तः। ॐ अधिदेवता प्रत्यधिदेवता सहिताय राहवे नमः। ॐ केतुं कृण्वन्न केतवे पेशो मर्या अपेशसे समुषद्भिरजायथाः। ब्रह्मा देवानां पदवे कवीनां ऋषिर्विप्राणां महिषो मृगाणाम्। शेनो गृध्राणागस्वधितिर्वनानागुं सोमः पवित्रमत्येतिरेभन्न। सचित्रचित्रं चितयन्तमस्मे चित्रक्षत्रचित्रतमं वयोधा। चन्द्रं रयिं पुरुवीरं बृहन्तं चन्द्रचन्द्राभिर्गृह्णते युवस्व। ॐ अधिदेवता प्रत्यधिदेवता सहितेभ्यः केतुभ्यो नमः। ॐ आदित्यादिनवग्रहदेवताभ्यो नमो नमः।